ఓం నమో లక్ష్మీనారాయణాయ నమః. ఈరోజు కనకదార స్తోత్రం మొత్తం చెప్పుకుంటున్నామండి. వందే వందారు మందారమిందిరానంద కందలం ఆమందనంద సందోహ బంధురం సింధురాననం అంగాహరేః పులకభూషణమాశ్రయంతి భృంగాంగనేవ ముకులాభరణం తమాలం అంగీకృతాఖిల విభూతిరపాంగలీలా మాంగళ్యదాస్తు మమ మంగళదేవతాయాః ముగ్ధా ముహుర్విదధతి వదనే మురారేః ప్రేమత్రపా ప్రణిహితాని గతాగతాని మాలాదృశో మధుకరీవ మహోత్పలేయా सा मे श्रियं दिशतु सागरसम्भवायाः विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशिन्निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकननीकपक्ष्मनेत्रम् भूत्यै भुवोन्मम भुजङ्गसयाङ्गनायाः बाह्वान्तरे मधुजितः श्रितकौस्तवेया हारावळीव हरिनीलमयी विभाति कामाप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालाम्बुजालिललितो रसिकैटभारे धाराधरे स्फुरति या तटितङ्गनेव मातः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः खलु यद्भवान् माङ्गल्यवादिमधुमादिनि मन्मदेन मय्या पतेतदेहमिन्दरस्मीक्षणार्धं मन्दालसं च मकरालय कन्यकायाः दद्यादद्यानुपवनो द्रविणाम्बुदारम् अस्मिन्न किञ्चन विहङ्गसिसो विशन्नि दुष्कर्मकर्ममपनीय चिराय दूरं नारायण प्रणयनी नयनाम्बुवाहः इष्टाविशिष्टमतयोऽपि ययादयाद्र दृष्ट्या त्रिभिष्टदपदं सुलभं लभन्ते दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषीष्ट मम पुष्करविष्टरायाः गीर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्मै नमस्ते श्रीभुवनेकगुरोस्तुरण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिबाननायै नमोऽस्तु दुग्धोदिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै नमोऽस्तु हेमाम्बुजपीठिकायै नमोऽस्तु भूमण्डलनायिकायै नमोऽस्तु देवादिदयापरायै नमोऽस्तु सारङ्गायुधवल्लभायै नमोऽस्तु देव्यै भृगुनन्दनायै नमोऽस्तु विष्णोरुरसिस्थितायै नमोऽस्तु लक्ष्मै कमलालयायै नमोऽस्तु दामोदरवल्लभायै नमोऽस्तु कान्त्यै कमलेक्षणायै
नमोऽस्तु भूत्यै भुवनप्रसूत्यै नमोऽस्तु देवादिभिरर्चितायै नमोऽस्तु नन्दात्मजवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षी त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासना विधिः सेवकस्य सकलार्धसम्पदः सन्तनोति वचनाङ्गमानसैः स्वां मुरारिहृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवळतमां सुखगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यम् दिग्भस्तिभिः कनककुम्भमुखावसृष्ट सर्वाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेष लोकादिनादगृहिणी अमृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय मामकिञ्चनानां प्रथमं पात्रमकृतिं दयायाः बिल्वाटवी मध्यलसत्सरोजे सहस्रपत्रे सुखसन्निविष्टाम् अष्टां पदाम्बोरुहपाणिपद्मां सुवर्णवर्णां प्रणमामि लक्ष्मीं कमलासनापाणिललाटे लिखितमक्षरपङ्क्तिमस्य जन्तोः परिमार्जयतातरं कृणिते धनिकद्वारा निवासदुःखदोग्धीम् अम्बोरुहं जन्मगृह्यं भवत्याः वक्षस्थलं भर्तृगृहं मुरारे कारुण्यतः कल्पय पद्मवासे लीलागृहं मे हृदयारविन्दम् स्तुवन्ति ये स्तुतिभिरमोभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणादिकं गुरुतरवाक्यवाचिनो भवन्ति ते भुवि बुधभाविदासयाः सुवर्णधारास्तोत्रं यश्चङ्कराचार्यनिर्मितं त्रिसन्ध्यं यः पठेन्नित्यं स कुबेरो समो भवेत्। ॐ श्री कनकधारास्तोत्रं सम्पूर्णम्। ॐ नमो लक्ष्मीनारायणाय नमः।